विष्णु सहस्रनामस्तोत्रम् अतर्यानम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारम् शक्ते पौत्रमकल्मषम् पराशरात्मजं वन्दे सुगतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् सुवर्गं कमर्चन्त प्राप्नुयुर्मानवा शुभम्। को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोऽधिकः तमेव चार्चयन् नित्यम् भक्त्या पुरुषमव्ययम्। ध्यायन् सुवर्णमस्यश्च यजमानस्तमेव च अनादिर्गणं विष्णुं सर्वलोकामहेश्वरम् लोकाध्यक्षं सुवन्दिष्यम् सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। ईश्वरे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं सवैरच्ये नरः सदा। परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं याति पुनरेवायुगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते यस्मिन् सहस्रमे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषीणां सहस्रस्य वेदो यस्तु महामतिः छन्दोनुष्टुप्तता देवो भगवान् देवकीसुतः अमृताक्षुद्भवो बीजम् शक्ते देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते। धन्यवाद।